प्रथमो दैव्यो विशक अहेगस्मंशधन्वनस्त्वमुभयोराज्ञयोर्जाम् याश्चते हस्तैषवः पराता भगवो बव अवदत्य धनुस्त्वगुं सहस्राक्षिशते शुदे विशीर्यशल्यानाम् तिरमेडिष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मयाक्परिभुजा नमस्ते अस्मायुधायानादताय दृष्णवे उभाभ्य मनो हेतिरस्मान् गृणक्तु विश्वतः अतो येष दिस्तवारे अस्मन्निदेहितम् हरिः ओम् नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलासि ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं तत्त्वजातं रक्तपुष्पैः पूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तुलंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्री वरदमूर्धाममदीते तं तमनेन साधयेत् अनेन गणपतिमभिषिञ्चते तवाग्ने भवते चतुष्ठ्यामनस्तं च पदे मेधावान् भवते इत्यदर्वणवाक्यं ब्रह्माद्या विद्यात् न विवेति तदातने ते यो दूर्वाङ्कुरै जजते तवै श्रवणोपमो भवते यो राज्यैर्यजते वेदावान् भवते य एवं वेद इत्युपनिषत् तन्मामवत तद्भक्तारमवत अवतु माम् अवतु भक्तारो ॐ शान्ति शान्ति शान्तिः श्री वरसिद्धि विनायक स्वामिने नमो नमः शुद्धोदकेन स्नापयामि पञ्चामृत अभिषेकाञ्च कुर्यात्